मेधाम् मे अश्विना बुधा वाधत्ताम् पुष्करस्रजा अप्सरा शुचजा मेधा गन्धर्वेषु च जन्मनः दैवीम् मेधा सरस्वती सामाम् मेधा सुरभिर्युषतागिस्ताः आमाम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामाम् मेधा सुप्रतीका जुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि यज्ञस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयि इन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजा मयि सूर्योऽभ्रा मेधाम् मे अश्विना बुधा वाधत्ताम् पुष्करस्रजा अप्सरा शुचजा मेधा गन्धर्वेषु च जन्मनः दैवीम् मेधा सरस्वती सामाम् मेधा सुरभिर्युषतागिस्ताः आमाम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्या ऊर्जस्वती पयसा पिन्वमाना सामाम् मेधा सुप्रतीका जुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि यज्ञस्तेजो दधातु मयि मेधा